श्रीगौरीवक्त्रपद्माका श्री विघ्नेशा गजानन उत्तिष्ठ सुरसं पूज्या त्रैलोक्यम् पालनम् कुरु श्रीगौरीवत्रपद्माका श्रीविघ्नेशा गजानन उत्तिष्ठ सुरसं पूज्या त्रैलोक्यम् पालनम् कुरु उत्तिष्ठोत्तिष्ठ हेरम्बा उत्तिष्ठ गणनायका उत्तिष्ठ करुणा पूर्णा भक्तानां भाग्यदायका उत्तिष्ठोत्तिष्ठ हेरम्बा उत्तिष्ठ गणनायका उत्तिष्ठ करुणा पूर्णा भक्तानां भाग्यदायका श्रीराखुवाहन शिवात्मज दिव्यगात्रा श्रीभिन्नदन्त धनुजान्तक सूक्ष्मनेत्रा सर्वातिदुःखशमना फणिराजसूत्रा देवा गणेश्वर विभो तव सुप्रभातम्